ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोऽन्वयातितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूभिः सक्षक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रप्रचण्डमनुपेदमपेदकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वबोधहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपं मतितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं भङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ पञ्चमोऽध्यायः। मैत्रेय उवाच भवो भवान्यानिधनं प्रजापते असल्कृताय अवगम्य नारदात् स्वपार्षदैः सैन्यं च तदद्विरर्भुभिर्विधातं विदं क्रोधम् अपराधमाददे। क्रुद्धः सुदष्टोषपुडः स दुर्जडिर्जडां तद्विवह्निः सडोग्रजो जजम् उत्कृत्य रुद्रसकससोतितो हसन् गम्भीरनादो विससर्जतां भुवि। तदोदिकायस्तनुवा स्पृशन्दिवं सहस्रबाहुर्कनरुक्त्रिसूर्यगृत् करालदंष्ट्राज्वलदग्निमूर्धजः कपालमाली विविधोद्यतायुधः तं किं किरोमदि गृणन्दमाहः बन्दाचलिं भगवान् भूतनादः दक्षं सयज्ञं जहिमद्भदानं त्वमग्रणीरुद्रबडांशको मे। आज्ञप्ते एवं कुपितेन मन्युना स देवदेवं परिचक्रमे विभुं मेने तदात्मानमसङ्गरं हसा मयीयसां तादसहस्रविष्णुम् अन्वीयमानस तु रुद्रपार्षदैः वृषं तदद्भिर्व्यदनत्सुरैभरम् उद्यम्य शूलं जगदन्धकान्दकं सप्राद्रर्वक्षोभणभूषणाङ्कृः अदर्त्विजो यजमान सदस्याः कुगुभ्युदीचां प्रसमीक्ष्य रेणुं तमकिमेतत् कुद एतद्रजो भूः दिदिद्विजा द्विजपत्न्यश्च दद्युः वादानबान्धीनहितन्दिदस्य वका प्राचीनबर्हिर्जीवदिहोग्रदण्डः गावो न काल्यन्द इदं कुदो रजो लोकोऽधुना किं प्रलयान कल्पते।
प्रसूतिमिश्रा स्त्रिय उद्विग्नचित्ता ऊर्जुर्विपाको व्यजिनस्यैषसस्य यत्पश्यन्दीनां दुहितॄणां प्रजेशः सुधां सदीमवदादवगागां यस्त्वन्दकाले व्युक्तजडाकलापका स्वशूलस्यूचर्पितदिग्गजेन्द्रः विदत्य नृत्यत्युदिदास्तदोर्ज्वदा नूचाटहासस्तनयित्तुनभिन्नभिग् अमर्शयित्वा तमसह्य तेजसं मन्युप्लुदं दुर्विशकं भ्रूकडया कलायदंष्ट्राभिरुदस्तभागणं स्यास्वस्ति किं कोपयतो विधातुः बह्वेवमग्भिग्भुग्नदृशोच्यमाने जनेन दक्षस्य मुहुर्महात्मनः उल्पेतुरुल्पा ततमाकसस्रशो भयावकादिविभूमौ च पर्यक् तावत् सनुद्रानुचरैर्मकोमकान् नानायुधैर्वामनकैयुरायुधैः पिङ्गैः पिशङ्गैर्मकरोदराननैः पर्याद्रवग्भिर्विदुरान्वरुद्रदाम् केचिद्बभग्न्यो प्राग्वंशं पत्नीशालां तदा परे सदा आग्निद्रशालां च तद्विकारं महानसं रुरुज्जुर्यज्ञपात्राणि तदैके नीयनानशन् कुन्देष्वमूत्रयन् केचित् बिभिद्धुर्वेदि मेखलाकाम् अबादन्दमुनीनन्य एगे पत्नीरदर्जयन् अपरे जगृहुर्देवान् प्रत्यासन्नान् पलायितान् भृगुम्बबन्धमणिमान् वीरभद्रप्रजापतिं चण्डीशभूषणं देवं भगं नन्दीश्वरो गृहीत् सर्व एव द्विजो दृष्ट्वा सदस्यासद्दिवौकसः तैरर्ध्यमानासु भृशं गावर्बृन्नैकदा द्रवन् जुह्वदः सुवहस्तस्य श्मश्रूणि भगवान् बबक भृगोर्लुल्लुञ्जे सदसि योगस्य श्मश्रुदर्शयन् भगस्य नेत्रे भगवान् पातितस्य रुषा भुवि उज्जहारः सदस्तोष्णा यस्य पन्दम् असुसुजयत् पृष्णा चापातयन्दानान् कालिङ्गस्य यदा बलक शप्यमाने गिरिमणि योधसन्दर्शयन् ददक आक्रम्योरसि दक्षस्य दिशद्दारेण हेदिना छिन्दन्नभीतदुर्धर्तुं न शक्नोत्रम्ब्यगस्तदा शस्त्रैस्त्रान्विदैरेवम् अनिर्भिन्नत्वचं हरक विस्मयं परन्मानोऽप्यो दद्यौ पशुपतिश्चिरं दृष्ट्वा संज्ञपनं योगं पशूनां सपदिर्मखे यजमानः पशोकस्य कायातेनाकरच्छिरक साधुवादस्तदा तेषां कर्म तत्तस्य शंसदां भूतप्रेतपिशाचानाम् अन्येषां तद्विपर्ययः जुहावैदच्चिरस्तस्मिन् दक्षिणाग्नावमर्षिदः तद्देव यजनं दग्ध्वा प्रादिष्टद्गुह्यकालयम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षयज्ञविध्वंसो नाम पञ्चमोऽध्यायः। श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। थैंक यू।